ध्येयमन्त्रेण प्रारम्भं कुर्मः। पठामि संस्कृतं नित्यं, वदामि संस्कृतं सदा, ध्यायामि संस्कृतं सम्यक्, वन्दे संस्कृतमातरम्। संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहम्। संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम्। संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम्। वन्दे संस्कृतमातरम्। गतदिने वयं सप्तसु विभक्तिषु कथं वाक्यानि रचनीयानि तस्मिन् विषये किञ्चित् पठितवन्तः। अद्य वयं एकम् अभ्यासं कुर्मः। यावत् शक्यं दीर्घं वाक्यं रचनीयम्। पूर्वम् अहं वदामि। अहम् एकं लघुवाक्यं वदामि, तत्र इतोपि एकं शब्दं भवन्तः योजयन्तु, अपरः एकं शब्दं योजयति, एवं वयं दीर्घं वाक्यं रचयामः। बालकः पठति। अत्र इतोपि एकं पदं योजयतु। कः योजयति प्रथमे? बालकः पठति। बालकः ग्रन्थं पठति। बालकः ग्रन्थं पठति। समीचीनम्। बालकः ग्रन्थालये ग्रन्थं पठति। बालकः ग्रन्थालये ग्रन्थं पठति। सम्यक्। बालकः क्रीडित्वा ग्रन्थालये किमस्ति? पुनः एकवारं वदतु। बालकः क्रीडित्वा ग्रन्थालये ग्रन्थं पठति। समीचीनम्। बालकः क्रीडित्वा ग्रन्थालये ग्रन्थं पठति। अनन्तरं बालकः गीतायाः श्लोकं पठति। पूर्णं वाक्यं, पूर्वं यदुक्तं तत् पुनः उच्चारयतु। पूर्वं बालकः क्रीडित्वा বালকः ক্রীড়িত্বা আগের জন কি বললো সেটাও বলতে হবে? ও আচ্ছা, বুঝতে পারিনি তাহলে, মানে শুনিনি তাহলে। बालकः क्रीडित्वा ग्रन्थालये ग्रन्थं पठति। इदानीं योजयतु। बालकः क्रीडित्वा ग्रन्थालये गीतायाः श्लोकं पठति। तर्हि ग्रन्थं कुत्र गच्छति? अच्छा, बालकः क्रीडित्वा ग्रन्थालये गीता इति ग्रन्थस्य श्लोकं पठति। ग्रन्थं पठति अस्ति, तत् ग्रन्थम् इदानीं ग्रन्थस्य इति न परिवर्तयेत्। ग्रन्थमि থাকবে। सा यद् उक्तवती तत् तथैव भविष्यति। তাহলে হবে भिन्नं पदं योजयतु। बालकः क्रीडित्वा ग्रन्थालये गीता ग्रन्थं হবে তো? गीता ग्रन्थं पठति। अस्तु, गीता ग्रन्थं पठति। पुनः बालकः क्रीडित्वा ग्रन्थालये
संस्कृतभाषायाः उपरि गीताग्रन्थं पठति। सम्यक्। संस्कृतभाषायाः अन्ये। नूतनं वाक्यं पुनः एकं ददामि। जननी पचति। ममतामयी जननी पचति। ममतामयी जननी पचति। अस्तु। ममतामयी जननी पाकशालायां व्यञ्जनं पचति। ममतामयी जननी पाकशालायां व्यञ्जनं पचति। अस्तु। ममतामयी जननी पाकशालायां हस्तेन व्यञ्जनं पचति। हस्तेन व्यञ्जनं पचति। अस्तु। ममतामयी जननी पाकशालायां हस्तेन व्यञ्जनं पचति। अपरः। ममतामयी जननी पाकशालायां हस्तेन पञ्चव्यञ्जनं पचति। ममतामयी जननी पञ्चव्यञ्जनं न पञ्च तर्हि व्यञ्जनानि भविष्यति। पञ्चव्यञ्जनानि। पञ्च इति त्यजतु, अन्यत् किमपि योजयतु, कारणं व्यञ्जनम् इति एकवारम् उक्तमस्ति। एकं व्यञ्जनम्। एकं व्यञ्जनम्। अस्तु। ममतामयी जननी पाकशालायां हस्तेन बालकस्य कृते व्यञ्जनं पचति। हस्तेन बालकस्य कृते व्यञ्जनं पचति। अस्तु। इतोपि कोऽपि योजयति वा? अस्तु। जनकः आपणं गच्छति। जनकः रेलयानेन आपणं गच्छति। सम्यक्। जनकः रेलयानेन पुत्रेण सह आपणं गच्छति। सम्यक्। पुत्रेण सह, रेलयानेन पुत्रेण सह। अनन्तरं जनकः पुत्रेण सह रेलयानेन वस्त्रं क्रीणितुम् आपणं गच्छति। वस्त्रं क्रेतुं, क्रीणितुं न भवति। क्रेतुम्। अपरः कोऽपि योजयति वा?
अस्तु। सार्धद्वादशवादने जनकः रेलयानेन पुत्रेण सह वस्त्रं क्रेतुम् आपणं गच्छति। समीचीनम्। अपरः कोऽपि योजयति वा? सार्धद्वादशवादने गृहतः जनकः वस्त्रं क्रेतुं रेलयानेन पुत्रेण सह आपणं गच्छति। अस्तु, सुन्दरम्। इदानीं क्रियापदानि वक्तव्यानि। अहं पठति इति वदामि, भवन्तः इतोपि एकमेकं क्रियापदं पठति, खादति, लिखति, हसति, एवं स्पष्टम्। एकवारं यद् क्रियापदम् उक्तं तद् पुनः वक्तुं न शक्नोति। चिन्तयतु, रिङ्कु महोदया खादति इति उक्तवती, तर्हि पुनः सुपर्णा महोदया खादति इति वक्तुं न शक्नोति। पुनः सुपर्णा महोदया वदति इति वदति चेत् शुभं महोदया पुनः वदति इति वक्तुं न शक्नोति। स्पष्टम्? एकस्य क्रियापदस्य पुनरुच्चारणं न भविष्यति। अहमेकं वदामि, गच्छति। द्युति महोदय, अहं नाम सूचयामि। द्युति महोदय वदतु। हसति। सुपर्णा जी। लिखति। रिंकू जी। अटति। शुभम जी। क्रीणोमि। क्रीणाति। पुनः वदतु। क्रीणाति। देविका जी। पठति। द्युति जी। उपविशति। सम्यक्। सुपर्णा जी। चलति। रिंकू जी। भ्रमति। शुभम जी। गायति। समीचीनं। देविका जी। पिबति। उत्तमं। द्युति जी। पश्यति। सुपर्णा जी। क्रन्दति। क्रन्दति। समीचीनं। रिंकू जी। जयति। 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 अस्तु। शुभम जी। प्रणमति। उत्तमं। प्रणमति। देविका जी। क्षम्यति। क्षम्यति। किमपि शाम्यति। अस्तु। द्युति जी। क्रीडति। क्रीडति। सुपर्णा जी। रक्षति। समीचीनं। रिंकू जी। दशति। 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 समीचीनं। शुभम जी। पूजति। पूजयति। पूजयति। समीचीनं। देविका जी। नृत्यति। उत्तमं। द्युति जी। उत्तिष्ठति। उत्तिष्ठति। समीचीनं। सुपर्णा जी। गर्जति। गर्जति। रिंकू जी। स्मरति। स्मरति। समीचीनं। शुभम जी। শুভম জি। ম্যাম একটু মনে করতে হবে। চিন্তায়তু। वादति।
वादति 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 इति न भवति। वादयति মানে বাজাচ্ছে। ओ वादयति समीचीनं वादयति। देविका जी वसति समीचीनम् उत्तमम्। शृणोति इदानीं वयम् इतोपि नूतनमेकां क्रीडां क्रीडामः। यथा अकारान्तपुंलिङ्गशब्दान् वयं पठितवन्तः। बालकः, गायकः, नायकः, चषकः पठितवन्तः। स्मरन्ति किम्? आम् महोदय। आम् वा न? आम्। आम्। हा। इदानीम् अकारान्तपुंलिङ्गशब्दाः वक्तव्याः। यथा अहम् एकवारम् एवमेव श्रावयामि, एकः वदिष्यति। बालकः, गायकः, नायकः, चषकः, पाचकः, क्रीडकः, लेखकः, नर्तकः, उद्यानपालकः, वृक्षः, आकाशः, मार्गः, हस्तः, पादः, दण्डः, दन्तः। स्पष्टं कथं वदामि? एवम् अकारान्तपुंलिङ्ग यत्र अकारान्त गायकः, नायकः एवमस्ति तादृशान् शब्दान् वदन्तु। एकः प्रथमे वदति। का प्रथमे वक्तुम् इच्छति? कति वक्तुं वयं गणनां कुर्मः। एकः कति शब्दान् वक्तुं शक्नोति? स्पष्टम्? कः प्रथमे वदति? वदामि वा? हम्म, वृक्षः वृक्षः, पर्वतः, पतङ्गः, केशः, नखः, करः, श्रमः, सागरः, काकः, शिष्यः, नृपः, हम्म, सचिवः, हम्म, छात्रः, समीचीनं। देवः, रामः, पुत्रः, हम्म, शिक्षकः, हम्म, अश्वः, हम्म, सिंहः, हम्म, पादपः, पादपः, कलशः, कलशः, नरः, नरः, अस्तु समीचीनं। बाणगः। साधु साधु 22 22 अन्ये गणनां कृतवन्तः। अस्तु अनन्तरं साधु ततोऽधिकं वक्तव्यं। 22 तः अधिकं प्रयत्नं कुर्वन्तु। हाँ महोदय। हा वदतु शुभं जी। द्वारः द्वारः न भवति, द्वारं। सा यद् उक्तवती तदपि पुनः वक्तुं शक्नोति। अत्र एषः नियमः नास्ति यत् तया उक्तं यत् तत् पुनः वक्तुं न शक्नोति इति नास्ति। भवान् स्वयं कति पुंलिङ्गशब्दान् वक्तुं शक्नोति तदेव वयं पश्यामः। आरम्भं करोतु। नर्तकः चषकः समीचीनं। विज्ञः विज्ञः किमस्ति? धनुर्धरः धनुर्धरः, पाठकः पाठकः, लेखकः नायकः गायकः नायकः गायकः। समीचीनं। शिवः
চট করে মনে আসে, একটু মনে করে বলতে হচ্ছে। चिन्तयतु। अस्तु, तर्हि इदानीं भवान् किञ्चित् चिन्तयतु, अपरः कोऽपि वदेत्, अन्तिमे पुनः भवान् वदतु। आम्। लेख्याकारः। अस्तु, शुभं जी, भवान् चिन्तयतु, विचिन्त्य पुनः वदिष्यति। अस्तु। इदानीं का वदति? अहं वदामि वा? रिङ्कु। हा। अजः, अनलः, अंशः, अङ्गुष्ठः, सूर्यः, तापः, रणः, कूर्मः, शशकः, हस्तः, पादः, चषकः, पर्वतः, विहगः, वृषलः, विचारकः, सचिवः, कार्यालयः, विद्यालयः, पुत्रः, लाभः, अर्थः, यशः, पवनः। यशः न भवति, यशस् इति शब्दः, ततः यशः इति अच्छा। नखः, देशः, देवः, दीपः, तण्डुलः, दर्पणः, गजः, छात्रः, छागः, शाकः, क्षारः, खञ्जः, वृत्तान्तः, शिरस्त्राणं হয় নাম শিরস্ত্রাণম হয়। शिरस्त्राणं नपुंसकलिङ्गम्। मार्जरः, सिंहः, सर्पः, व्याधः, रासवः, गर्दभः, कृषकः, শাকः বলেছি, मनुष्यः, भृत्यः, शिष्यः, अमात्यः, विचारकः, वर्णः, चन्द्रः, वासवः, तडागः, याल्मः। पर्याप्तम्। एषा 40 अधिकान् शब्दान् प्रायः उक्तवती अस्ति। उत्तमम्। इतोपि अनन्तरं का वदति? देविका। नायकः, बालकः, शिक्षकः, अध्यापकः, काकः, अमात्य, आचार्य, सूर्यः, पुत्रः, सैनिकः, अश्वः, वृक्षः, नृपः, हस्तः, असुरः, कण्ठः, काकः, केशः, नरः। अस्तु, समीचीनम्, उत्तमम्। अनन्तरं अहं वदामि वा? आम्। आसन्दः, छात्रः, शिक्षकः, वैद्यः, कण्डोलः, देवः, गायकः, कृषकः, शासकः, कारागारः, शुनकः, कूर्मः, प्रातः, अद्यः, श्वः, परश्वः, प्रपरश्वः, परह्यः, ह्यः। अद्य, श्वः, परश्वः, प्रपरश्वः, एतत् सर्वम् अव्ययमस्ति।
यद्यपि विसर्गः अस्ति तथापि श्वः परश्वः प्रापरश्वः एतस्य परिवर्तनं न भवति। पुल्लिङ्गशब्दः न अव्ययमस्ति। এগুলো পুংলিঙ্গ শব্দ নয়, এগুলো অব্যয়। अस्तु? হ্যাঁ। হুম। समुद्रः वंशः হুম, हंसः হুম, दन्तः হুম, भूमण्डलः सुदर्शनः सुन्दरः হুম, देशः पुत्रः হুম। भूतः समीचीनम्, उत्तमम्। शुभं जी पुनः वदति वा? महोदय। वदतु। कर्मः वर्मः किमस्ति? धर्मः कर्मः न, कर्मः नपुंसकलिङ्ग, कर्म नपुंसकलिङ्गशब्दः, धर्मः भवति, कर्म न भवति। महोदय धर्मः धर्मः वर्मः वर्म अपि न भवति। तादृशं कठिनं किमर्थं चिन्तयति? यत् सर्वम् अहं यदा पाठितवती, वृक्षः, सुधाखण्डः, चषकः, लेखकः, गायकः, अहं चित्राणि अपि दर्शितवती, तन्त्रज्ञः, शिक्षकः, अध्यापकः, एतादृशं चिन्तयन्तु। नूतनं तादृशं न चिन्तनीयम्। यत् सर्वं कक्षायां भवान् श्रुतवान् तादृशान् शब्दान् एव स्मरति चेत् उत्तमम्। स्यूतः समीचीनम्। स्यूतः सुधाखण्डः सुधाखण्डः वसुध मित्रः मित्रः इत्युक्ते सूर्यः। अस्तु, दन्तफेनः, दण्डः, दर्पणः, दन्तकुच्चः दन्तकूर्चः, समीचीनम्। सङ्गणकज्ञः सङ्गणक, साधु, सङ्गणकज्ञः। महादेवः महादेवः। इन्द्रः वरुणः मित्रः मित्र एकवारम् उक्तवान्। अस्तु, एवं चिन्तयन्तु। घटः, दण्डः, ग्रामः, कृषकः। अस्तु, उत्तमम्। इदानीं गृहे यानि वस्तूनि भवन्ति, गृहे भवतां गृहे, मम गृहे, गृहे कानि कानि वस्तूनि, वस्तूनां नामानि। तथा अहं वदामि। दूरदर्शनं, द्विचक्रिका, स्थालिका, चषकः, एवं गृहवस्तूनि, गृहे यानि यानि वस्तूनि भवन्ति। एकमेकं वदन्ति वा? आसन्दः समीचीनम्। आसन्दः, उत्पीठिका उत्पीठिका, उत्तमम्। शीतकम् युतकम्, स्यूतः स्यूतः, कूपी कूपी,
संगणकम् सङ्गणकम् संचिका हम्म? संचिका न अवगच्छामि, पुनः वदतु। संचिका सञ्चिका, समीचीनम्। दूरवाणी, दीनदर्शिका दीन दीनदर्शिका दीनदर्शिका, कपाटिका दूरवाणी किम्? कपाटिका कपाटिका, दर्बी दर्वी, स्थालिका स्थालिका, कण्डलः कण्डोलः, चमसः चमसः, अग्निपेटिका सिक्थवर्तिका हम्म, स्थालिका, अंकनी लेखनी द्रोणी समीचीनम्। इतोपि व्यजनम्, व्यजनम्, अस्तु। पुस्तकम्, पुस्तकम्, लेखनी, किं लेखनी? आम् महोदय, फेनकम् लेखनी, फेनकम्, अस्तु। इदानीं विद्यालये यानि वस्तूनि भवन्ति, वदतु। सुधाखण्डः, सुधाखण्डः, कृष्णफलकम् पुस्तकम्, उत्पीठिका भवति, आसन्दः भवति। उत्पीठिका, आसन्दः, समीचीनम्। सञ्चिका अपि अस्ति सञ्चिका, ग्रन्थकारः भवति। ग्रन्थागारः, ग्रन्थालयः, सङ्गणकम् सङ्गणकम्, समीचीनम्। दूरवाणी, दूरवाणी, अस्तु, उत्तमम्। वयं सप्तककारान् पठितवन्तः, स्मरन्ति वा? आम् महोदय कति कदा कुतः कथं किमर्थम्। कुत्र, कति, कदा, कुतः, कथं, किमर्थम्। किं, कुत्र, कति, कदा, कुतः, कथं, किमर्थम्। इदानीं वयं वाक्यानि रचयामः सप्तककारद्वारा। एकः प्रश्नं करोति, अपरः उत्तरं वदति। द्युतिजी, सुपर्णाजी, द्युतिजी प्रश्नं करोतु, सुपर्णाजी उत्तरं वदिष्यति। किं, कुत्र, कति, कदा, कुतः, कथं, किमर्थम्। वाक्यानि रचयितुं शक्नुवन्ति खलु? भवती किं करोति उत्तरम्। अहम् इदानीं पठामि। इदानीं सुपर्णाजी प्रश्नं करोतु, पुनः द्युतिजी उत्तरम्। भवती किं करोति अधुना।
अहम पठामि। इदानीं कुत्र द्वारा द्युतिजी किम् अभवत् कुत्र? सुपर्णा महोदया कुत्र गच्छति? अहं विश्वविद्यालयं गच्छामि। भवत्याः गृहं कुत्र अस्ति? मम गृहं कलकत्ता नगरे अस्ति। समीचीनम्। इदानीं कति? रिङ्कुजी शुभंजी कति? भवतः हस्ते कति अङ्गुलीयकानि सन्ति? मम हस्ते 5 अङ्गुलीय अस्ति। अङ्गुलीयकानि इत्युक्ते रिङ्ग् आङ्टी। आङ्टी आमाम्। स्पष्टं? तर्हि अङ्गुलीयकानि अथवा अङ्गुलीयकानि अङ्गुलीयकानि। यदि फिङ्गर् इति बोधयति चेत् तर्हि अङ्गुल्यः। अस्तु, अनन्तरं शुभंजी कति द्वारा प्रश्नं पृच्छतु। तव गृहे कति संस्कृत ग्रन्थानि अस्ति? ग्रन्थानि न, कति संस्कृतग्रन्थाः सन्ति। सर्वदा कति द्वारा प्रश्नं करोति चेत् बहुवचने प्रश्नः भवति। कति सन्ति? कदाचित् उत्तरम् एकवचने भवितुमर्हति। यथा भवतः गृहे कति दूरदर्शनानि सन्ति? उत्तरम् एकं दूरदर्शनम् अस्ति। किन्तु प्रश्नकरणकाले कति द्वारा प्रश्नं करोति चेत् कति सन्ति। स्पष्टं शुभंजी? आं महोदय। तर्हि पुनः एकवारं प्रश्नं करोतु। कति द्वारा? तव गृहे कति संस्कृतग्रन्थानि ग्रन्थानि न, ग्रन्थाः सन्ति? मम गृहे अनेकाः ग्रन्थाः सन्ति। समीचीनम्। कदा? रिङ्कुजी कदा? महोदय काके जिज्ञेस करबो, भवती ना भवान्? न न, शुभंजी वदिष्यति उत्तरम्। अच्छा, कदा? भवान् कदा महाविद्यालयं गच्छति? अहं 8:30 महाविद्यालयं गच्छामि। इदानीं भवान् पृच्छतु कदा द्वारा। भवती कदा संस्कृत पठति? संस्कृतं पठति। समीचीनम्। अहं प्रातः 6:00 संस्कृतं पठामि। समीचीनम्। उत्तमम्। अनन्तरं देविकाजी, रिङ्कुजी, अवशिष्टः अस्ति कः? सुपर्णाजी उक्तवती? आं महोदय। तर्हि रिङ्कुजी पुनः देविकाजी। कुतः?
कुतः आगच्छति भवान् भवान् वा भवति? भवति कुतः आगच्छति भवति अहं गृहतः आगच्छामि। भवती कुतः आगच्छति? अहं देवालयतः आगच्छामि। अस्तु। समीचीनम्। अनन्तरं कथं? कः वदति कथं द्वारा प्रश्नं करोतु? व्यञ्जनानि कथमस्ति? पुनः एकवारं। व्यञ्जनानि कथमस्ति? व्यञ्जनानि कथम् अस्ति? उत्तरं कः वदिष्यति? व्यञ्जनानि सम्यक् सन्ति। व्यञ्जनानि कथं सन्ति इति प्रश्नः। उत्तरं व्यञ्जनानि सम्यक् सन्ति। व्यञ्जनानि स्वादिष्टानि सन्ति। उत्तमः सन्ति न भवति? उत्तमानि सन्ति। उत्तमानि सन्ति। किमर्थम्? किमर्थम्? भवती किमर्थं धावति? भवती किमर्थं धावति। धावति? उत्तरं वदतु। का वदति इति पश्यामि। रेलयानं गृहीत्वा धावामि। रेलयानं ग्रहीतुं धावयामि। रेलयानं ग्रहीतुं धावामि। रेलयानं गृहीतुं धावामि। समीचीनम्। अनन्तरम् अपरः कोऽपि किमर्थं द्वारा प्रश्नं करोतु। भवती किमर्थम् अत्र आगतवती? अहं संस्कृतशिक्षणार्थम् अत्र आगतवती। अत्र आगच्छामि। इदानीं किं द्वारा पञ्चप्रश्नाः, कोऽपि एकः, केवलं प्रश्नवाक्यानि। यथा अहं वदामि तत् किं, किं पत्रं, किं फलं, भवतः नाम किं, पर्वतस्य नाम किं, भवान् किं खादति। एवं किं द्वारा पञ्च। भवान् वदामि वा? वदतु। भवान् किं पठति? भवान् किं लिखति इदानीं? भवान् किं धारयति? भवती किम् आनेतुं गच्छति? अहं किं तत्र गच्छामि?
अहं किं तत्र गच्छामि। अहं किं तत्र गच्छामि तस्य অর্থ মানে হচ্ছে আমি কেন ওখানে যাব, মানে কোনো যাওয়ার কোনো কারণ নেই। তত্র কিমर्थम, কেন, আচ্ছা। কিমर्थम। अहम इदानीं किं खादामि। हम्म, भवती किं पश्यति, भवती किं क्रीणोति, क्रीणति न क्रीणाति। क्रीणाति, सः किं पश्यति, एषा किं क्रीडति, सः किं लिखति, सः किं लिखति, किं लिखति, अस्तु किं लिखति। अस्तु, इदानीं कुत्र द्वारा, कुत्र पञ्चप्रश्नः। वदामि वा। वदतु। बालकः पठनार्थं कुत्र गच्छति, सः कुत्र आगतवान्, सः कुत्र आगतवान्। अस्तु, नदिया जिला कुत्र अस्ति, दुर्गामन्दिरं कुत्र विद्यते, नदिया जिलायां गंगा नदी कुत्र अस्ति। अन्ये किं कुत्र, कुत्र द्वारा अपरः कोऽपि एकः वदतु। कुत्र, कति, कति द्वारा। उत्पीठिकायां कति पुस्तकानि सन्ति, गृहे कति व्यजनानि सन्ति, विद्यालये कति शिक्षकाः सन्ति, कक्षायां कति छात्राः सन्ति, वृक्षे कति विहगाः सन्ति, वृक्षे कति विहगाः सन्ति। गृहे कति सङ्गणकानि सन्ति, गृहे कति समीचीनं। कदा, अपरः कोऽपि, कदा। रामः कदा अयोध्यां गच्छति, सः कदा मन्दिरं गच्छति, रमा कदा उत्तिष्ठति, कदा वयं तत्र गच्छामः। शीला कदा लेखनं करोति,
समीचीनम्। कुतः? अन्य कापि? कुतः? कुतः जलम् आनयति? कुतः वस्त्रं क्रीणाति? कुतः कुतः व्यञ्जनं खादति? कुतः व्यञ्जनं खादति? अस्तु। कुतः कुतः पश्यति? कुतः? कुतः अहं वदामि वा? कुतः प्रति धावति? अस्तु, हा पर्याप्तं, हा वदतु। कुतः गङ्गा प्रवहति? कुतः रेलयानम् आगच्छति? कुतः मार्जारः गच्छति? कुतः सेवकाः गच्छन्ति? कुतः कुतः छात्राः आगच्छन्ति? कुतः सैनिकाः आगच्छन्ति? उत्तमम्। कथं? कथं द्वारा? मार्जारः कथं वदति? व्याघ्रः कथं गर्जति? शिशुः कथं क्रन्दति? रमा कथं पठति? नरः कथं गच्छति? বিহগাः कथं ওরাকে কি হবে না? উড্ডয়ন্তি? দয়তে। दयन्ते। বিহগাः कथं दयन्ते? अस्तु। किमर्थम्? किमर्थम्? किमर्थं सः क्रुद्धति? पुनः एकवारं वदतु। किमर्थं सः क्रुद्धति? किमर्थं सः कार्यालयं गच्छति? रमा भोजनालयं किमर्थं गच्छति? किमर्थं धनम् उपार्जति? किमर्थं धनम् उपार्जति? धनम् उपार्जयति? किमर्थं शिष्यः गुरुं निकषा आगच्छति? अस्तु।
समीचीनम्, उत्तमम्। किमर्थं सः বইছে सः সংস্কৃত কি হবে? किं বইছে। पुनः वदतु, নদী वाक्यं प्रयत्नं करोतु। किं নদীতে নদী বইছে এরকম वहति वहति ভাতি। प्रवहति, नदी বইছে, नदी प्रवहति। किमर्थं सः शनैः शनैः एव वाक्यं वदति? किमर्थं सः शनैः शनैः वाक्यं वदति? उत्तमम्। अस्तु, प्रातः आरभ्य रात्रिपर्यन्तं भवन्तः किं किं कुर्वन्ति? दिनचर्यां वदन्ति वा? अहं प्रातः 4:30 उत्तिष्ठामि, उत्थाय हस्तमुखं प्रक्षालयामि, हस्तमुखं प्रक्षाल्य योगासनं करोमि। एवं भवन्तः यद् यद् कुर्वन्ति, कदा उत्तिष्ठन्ति, किं किं कुर्वन्ति, एकः वदन्ति वा? अहं वदामि वा? रिङ्कु वदतु। अहं प्रातः 6:00 उत्तिष्ठामि, तदनन्तरं हस्तमुखं प्रक्षालयामि, हस्तमुखं प्रक्षाल्य अल्पाहारं करोमि, तदनन्तरं पठामि, पठित्वा अहं स्नानं करोमि, स्नानं कृत्वा 9:30 भोजनं करोमि, तदनन्तरम् अहं विद्यालयं गच्छामि, विद्यालयं गत्वा अहं पठामि, तदनन्तरं 2:00 अहं क्रीडामि, अहं क्रीडित्वा पुनः पठामि, पठित्वा अहं विद्यालयात् गृहम् आगच्छामि, गृहम् आगत्य अहं हस्तमुखं प्रक्षालयामि, तदनन्तरम् अहं अल्पाहारं करोमि, तदनन्तरं अल्पाहारं कृत्वा तदनन्तरं विश्राम कराटाके कि होबे? विश्रामं करोमि, विरामम एरकम होबे ना? हरि ओम। महोदय विश्राम करा कि होबे ना? हाँ, विश्रामं स्वीकरोमि। विश्रामं स्वीकरोमि, तदनन्तरं दूरवाणीं पश्यामि, दूरवाणीं पश्यामि। अस्तु, समीचीनम्। अपरः कोऽपि एकः वदतु। अन्यः कोऽपि? हम प्रथम থেকে বলতে হবে? हाँ, यथा इच्छा वदतु, चिन्ता नास्ति। अहं प्रातः 5:30 उत्तिष्ठामि, तदनन्तरं स्नानं करोमि, स्नानं कृत्वा भोजनं करोमि, भोजनं कृत्वा पठामि, पठित्वा पुनः 12:30 खादामि, खादित्वा पुनः पठामि, पठित्वा किञ्चित् लिखामि, तदनन्तरं सायंकाले अहं संस्कृतकक्षां पश्यामि,
तदनन्तरं नववादने पुनः खादामि, खादित्वा दशवादने निद्रां गच्छामि। समीचीनम्। अपरः कोऽपि वदति वा? वदति वा कोऽपि? अस्तु, अहं एकां कथां श्रावयामि। श्रोतुमिच्छन्ति वा? आं महोदय। आम्। अस्तु। एका वृद्धा माता आसीत्। का आसीत्? एका वृद्धा माता आसीत्। तस्याः 4 पुत्राः आसन्। तस्याः 4 पुत्राः आसन्। तस्याः कति पुत्राः आसन्? तस्याः तस्याः 4 4 पुत्राः आसन्। तस्याः 4 पुत्राः आसन्। वृद्ध्या मातायाः वृद्धयाः 4 पुत्राः आसन्। मातायाः কি হবে? न भवति, मातुः भवति। ओ हा हा, वृद्धा मातुः। 4 पुत्राः आसन्। तदा अस्माकं देशः पराधीनः देशः आसीत्। स्वतन्त्रतायै युद्धं चलति। भारतदेशः पराधीनः देशः आसीत्। स्वतन्त्रतार्थं युद्धं प्रचलति। वृद्धा तस्याः प्रथमं पुत्रम् आह्वयति। वृद्धा किं करोति? तस्याः प्रथमं पुत्रम् आह्वयति। वदति, इदानीं युद्धं प्रचलति। स्वतन्त्रतायै युद्धं प्रचलति। भवान् युद्धक्षेत्रं गच्छतु, युद्धं करोतु, देशे स्वतन्त्रताम् आनयतु। वृद्धायाः वचनं श्रुत्वा प्रथमः पुत्रः युद्धक्षेत्रं गच्छति। कः युद्धक्षेत्रं गच्छति? प्रथमः पुत्रः युद्धक्षेत्रं गच्छति। प्रथमः पुत्रः कुत्र गच्छति? प्रथमः पुत्रः युद्धक्षेत्रं गच्छति। युद्धक्षेत्रं गच्छति। तत्र युद्धं करोति, वीरत्वेन युद्धं करोति। किन्तु क्षम्यतां, विच्छिन्नः अभवत्। सः युद्धक्षेत्रं गच्छति, तत्र वीरत्वेन युद्धं करोति।
किन्तु युद्धं कृत्वा सः युद्धक्षेत्रे मृतः। तस्य शरीरं गृहं प्रति आनयति। वृद्धा माता पुत्रस्य मृतशरीरं दृष्ट्वा रोदनं करोति। अनन्तरं द्वितीयपुत्रम् आह्वयति। द्वितीयपुत्रं वदति, भवतः अग्रजः देशस्य कृते युद्धं कृतवान्, किन्तु इदानीं पर्यन्तं देशे स्वतन्त्रता नास्ति। भवान् अपि युद्धक्षेत्रं गच्छतु, युद्धं करोतु, देशस्य कृते युद्धं करोतु। तदा द्वितीयः पुत्रः अपि युद्धक्षेत्रं गच्छति। सः अपि तत्र युद्धं करोति। एकसप्ताहं यावत् सः वीरत्वेन युद्धं कृतवान्, किन्तु दुर्भाग्यवशात् सः अपि युद्धक्षेत्रे मृतः। तस्य शरीरमपि गृहम् आगच्छति। वृद्धा माता द्वितीयपुत्रस्य मृतशरीरं दृष्ट्वा बहु रोदनं करोति। तत्र ग्रामीणजनाः अपि आगच्छन्ति। ते वदन्ति, भवत्याः इतोपि 2 पुत्रौ स्तः, पुनः युद्धक्षेत्रं न प्रेषयतु। एवम् उक्त्वा ग्रामीणजनाः स्वस्वगृहं गच्छन्ति। अनन्तरं वृद्धा पुनः तृतीयं पुत्रम् आह्वयति। वदति, भवतः अग्रजद्वयं वीरत्वेन युद्धं कृतवान्, किन्तु इदानीं पर्यन्तम् अस्माकं देशः पराधीनः देशः अस्ति। युद्धं प्रचलति, भवान् अपि युद्धक्षेत्रं गच्छतु। सः अपि युद्धक्षेत्रं गतवान्, किन्तु पुनः सः अपि मृतः। तस्य अपि शरीरं गृहं प्रति आगच्छति। तद् दृष्ट्वा ग्रामीणजनाः भर्त्सनां कुर्वन्ति। ते वदन्ति, भवती किमर्थं वारं वारं एकमेकं पुत्रं युद्धक्षेत्रं प्रेषयति? पुनः ग्रामीणजनाः वदन्ति, भवत्याः इतोपि एकः एव पुत्रः, कनिष्ठः पुत्रः अवशिष्टः अस्ति। एतं पुत्रं युद्धक्षेत्रं न प्रेषयतु इति उक्त्वा ते गच्छन्ति। अनन्तरं वृद्धा माता कनिष्ठपुत्रमपि आह्वयति। वदति, भवान् अपि युद्धक्षेत्रं गच्छतु, युद्धं करोतु,
अस्माकं देशः पराधीनः देशः अस्ति, देशस्य कृते युद्धं करोतु, वीरत्वेन युद्धं करोतु, अवश्यं स्वतन्त्रताम् आनयतु इति। एवं कनिष्ठः पुत्रः अपि युद्धक्षेत्रं गच्छति, तत्र युद्धं करोति, वीरत्वेन युद्धं करोति। तदा देशे वार्ता आगच्छति, वेतारमाध्यमेन वार्ता आगच्छति यत् इतोपि दिनद्वयं वा दिनत्रयम् अवशिष्टमस्ति, अस्माकं देशे स्वतन्त्रता आगमिष्यति, अस्माकं जयः भविष्यति इति। तदा वृद्धा मातुः वृद्धायाः आनन्दः भवति, किन्तु दुर्भाग्यवशात् तद्दिने तस्य कनिष्ठः पुत्रः अपि मृतः, तस्यापि शरीरं गृहम् आगच्छति। तदा ग्रामीणजनाः वृद्धां भर्त्सति, किमर्थं भवती रोदनं करोति? इदानीं रोदनं कृत्वा कः लाभः? वृद्धायाः 4 पुत्राः मृतः, तर्हि तस्याः कियत् कष्टं, सा बहु रोदनं करोति। तदा ग्रामीणजनाः वदन्ति, इदानीं रोदनं कृत्वापि लाभः नास्ति, किमर्थं रोदनं करोति? वयं पूर्वम् उक्तवन्तः, भवती न प्रेषयतु, भवती तु न श्रुतवती। तदा वृद्धा माता उत्तरं ददाति। किं वदति जानन्ति वा? वृद्धा वदति, मम 4 पुत्राः मृतः, तदर्थमहं रोदनं न करोमि। किमर्थं मम 100 पुत्राः न सन्ति, यम् अहं पुनः युद्धक्षेत्रं प्रेषयितुं शक्नोमि, अहं तदर्थं रोदनं करोमि इति। कथायाः अर्थं ज्ञातवन्तः वा? आं महोदय। एवं भवन्तः अपि बङ्गभाषायां यां कथां जानन्ति, लघु लघु कथां, तत्सर्वं संस्कृतेन वक्तुं प्रयासं कुर्वन्तु। इदानीं कोऽपि तादृशीं कथां श्रावयति वा? कामपि कथां, काकस्य, शृगालस्य, यथा इच्छा। कोऽपि श्रावयति वा? अहं वदामि वा महोदय? पश्यन्तु, सुपर्णा वदतु। एकदा एका पिपीलिका नदीतटे अक्रीडत्। क्रीडित्वा अकस्मात् सा जले अपतत्। तस्मिन् समये एकः विहंगः पिपीलिकां दृष्टवान्। सः वृक्षात् एकं पर्णं स्वीकृत्य तत्क्षणात् पिपीलिकायाः पार्श्वे आगत्य पिपीलिकायै जले पर्णं दत्तवान्। पिपीलिका पर्णस्य उपरि यदा आगतवती तदा विहंगः पिपीलिकया सह पर्णम् ओष्ठे नीत्वा भूमौ पर्णम् अस्थापयत्। पिपीलिका विहंगस्य कृते धन्यवादं प्रदत्तवती। सापि विहंगस्य कृते उपकारं करिष्यति इति चिन्तयित्वा स्वस्थानं प्रति गतवती। एकदा विहंगः यदा वृक्षस्य शाखायाम् आसीत् तदा विहंगं प्रति बाणनिक्षेपणे उद्यतम् एकं वृद्धं पिपीलिका दृष्टवती।
एवं दृष्ट्वा सा झटिति व्याधस्य पादपृष्ठस्य उपरि दंशनम् अकरोत्। अनेन कारणेन व्याधः लक्ष्यभ्रष्टः अभवत्। एवं दृष्ट्वा विहगः अपि अन्यत्र गतवान्। अनेन रूपेण पिपीलिका अपि विहगस्य प्राणं रक्षितवती। प्राणान् रक्षितवती। अस्तु, समीचीनम्, उत्तमम्। अपरः कोऽपि? लघुकथां प्रयत्नं करोतु। अशुद्धं भवति चेत् अहं साहाय्यं करोमि। अहं वदामि। वदतु। एकदा कश्चित् सरोवरे एकः कूर्मः आसीत्। तस्य मित्रता शासकेन सरोवरे कस्मिंश्चित् सरोवरे एकः कूर्मः आसीत्। तस्य मित्रता शासकेन सह अभवत्। एकदिनं হবে তো না? एकस्मिन् दिने तौ चिन्तयतः यत् आवां वनस्य प्रान्तं गमिष्यावः। अतः एतत् कार्ये कः प्रथमं गमिष्यति? तदा कूर्मः वदति, अहं तत्र प्रथमं गमिष्यामि। एतत् श्रुत्वा शासकः वदति, त्वं शनैः गच्छसि। केन प्रकारेण त्वं तत्र प्रथमं गमिष्यसि? तदा कूर्मः वदति, परिश्रमेण कोऽपि सम्भवति। अतः कोऽपि कार्यं सिद्ध्यति। किमपि कार्यं सिद्ध्यति। तदा तौ गमनकार्यम् आरम्भयतः। आरब्धवन्तौ তারা মানে দৌড়ানো বা যাওয়া শুরু করলো। गमनकार्यम् आरब्धवन्तौ, आरब्धवान्, आरब्धवन्तौ, तौ आरब्धवन्तौ। ম্যাম বর্তমানে যদি মানে বর্তমান কালে আরম্ভ করছে এরকম যদি বোঝায়, বর্তমান কালে বললে পরে এটা তো মানে আরব্ধবান বন্ত যদি বলি তাহলে তো ম্যাম অতীত কালে হয়ে গেল। कथा अतीतकाले एव वक्तव्या भवति। अस्तु अस्तु अस्तु, वदतु। वर्तमाने वक्तुमिच्छति चेत् वदतु। गमनकार्यम् आरम्भयतः। तदा भयतः न भवति, आरभते, आरभ्यते। तदा शासकः शीघ्रं वनस्य प्रान्तं गच्छति। पुनः तत्रात् आगम्य पश्यति च कूर्मः तत्र स्थाने अवस्थितः अस्ति। शासकः चिन्तयति, अहं कश्चित् कालं মানে কিছুক্ষণ ঘুমিয়ে নি, এটা কিছু বলবো, কশ্চিৎ কালম নিদ্রাম গমিষ্যামি। এইতৎ চিন্তয়িত্বা সহ নিদ্রাং যাতি।
निद्रात् उत्थाय सः भवति निद्रायाः उत्थाय अथवा निद्रातः निद्रातः उत्थाय सः वनस्य प्रान्तं गच्छति तदा पश्यति च कूर्मः तस्य पूर्वं तत्र गतवान् एतद्दृष्ट्या शासकः लज्जितः सः वदति परिश्रमेण किमपि कार्यं सम्भवति इति तस्य वाक्यं सत्यम् समीचीनम् उत्तमम् अपरा कोऽपि शुभम महोदय भवान् शुभम जी महोदय प्रयत्नं करोतु बङ्गभाषया यत् जानाति तस्यैव परिवर्तनं कर्तुं प्रयत्नं करोतु अहं साहाय्यं करोमि अथवा हास्यकणिकां वा किमपि किं মাথায় আসছে श्रावयति না ম্যাডাম একদম মাথায় আসছে না এখন तर्हि चिन्तयतु किञ्चित् किमपि वक्तव्यमेकां विनोदकणिका हास्यकौतुकं यद् भवति तत् तादृशं भवतु किमपि लघुकथा अथवा काकस्य कथामेव श्रावयतु अहं यत् श्रावितवती पूर्वम् अपरा का अस्ति देविकाजी उक्तवती वा ম্যাডাম আমি একটু বাইরে আছি, আমি একটু পরে বলছি। अस्तु द्युति महोदय एकस्मिन् काले एकः राजकुमारः आसीत्। राजकुमारः अति सुदर्शनः। भवतः चिन्तितवान् मम रूपः चिरन्तन अस्ति। सः चिन्तितवान् शाश्वतं चिरन्तनं शाश्वतम् अस्ति मम रूपः शाश्वतम् अस्ति। रूपम् मम रूपं शाश्वतम् अस्ति। राजकुमारस्य राज्ये एकः बुद्धिमानः अपि आसीत्। बुद्धिमान् अपि आसीत्। बुद्धिमान् सभायाम् उपस्थितं वदति अहम् एकः उपाय इति प्रमाणं कर्तुं शक्नोमि। रूपं शाश्वतं नास्ति। राजदरबारे राजकुमारेण सह मन्त्र्यः सर्वे पश्यति। एकः जलपूर्णकण्डोलः राजकुमार पश्यति जलपूर्णकण्डोलात् एकः चमसः जलम् अन्यकण्डोले রাখা সত্ত্বেও সংস্কৃত কি হবে? রাখা সত্ত্বেও জলপূর্ণ কণ্ডলাत् एकः चमसः जलम् अन्यकण्डोले एकचमसपरिमितं जलम् अन्यस्मिन् कण्डोले
अन्यस्मिन् कण्डोले हाँ। রাখা সত্ত্বেও किमस्ति? রাখা সত্ত্বেও हाँ, अन्यस्मिन् कण्डले स्थापने सति स्थापने सति कण्डोले जलं समान দেখাচ্ছে। कण्डोले पूर्णः कण्डलः इति दृश्यते। कण्डोलः पूर्णः इति दृश्यते। कण्डोलः पूर्णः इति दृश्यते। परन्तु सत्यार्थे कण्डोलात् जलं ह्रास्यति समयः मुखात् रूपः हर्षति। नामवाक्यं किमस्ति अन्तिमे? মানে হরণ করছে, সেটা হর্ষতি হবে না হ্রাস্যতি? হরণ করা হরতি। হরতি। আর হ্রাস হচ্ছে মানে কমে যাচ্ছে। हाँ, ह्रासं प्राप्नोति। ह्रासं प्राप्नोति। यथा जलस्य ह्रासः भवति तथैव रूपमपि तथा खलु। মানে सत्यार्थे इव कण्डोलात् जलस्य হ্রাস হচ্ছে। আরেকবার বলবেন? হ্রাস্যতি। समयः मुखात् रूपं हर्षति। हरति। अस्तु। कालः समयः न, कालः मुखात् रूपं हरिष्यति। हरति। अस्तु, समीचीनं। रूपं चिरन्तन न राजकुमार। धन्यवादः राजकुमारः उक्तवान् इति। तस्य उपलब्ध्या राजकुमारः विनम्रता सहित बुद्धिमानाय धनं ददाति। बुद्धिमते धनं ददाति। अनन्तरं देविकाजी वदति वा? ओ देविकाजी बहिरस्ति। वदामि। एकस्मिन् स्थाने द्वौ भ्रातरौ स्तः। तयोः पितुः मरणात् परं तयोः एकः गावी नीत्वा ভাগ করে নেবে। এটা কি হবে? ভাগ করে নেবে। তাদের পিতার মৃত্যুর পর সেই মরণাৎ পরম তয়োः गावीं। पुनः एकवारं प्रथमतः वदति वा? कति द्वयो भ्रातरौ स्तः। तयोः पितुः मरणात् परं तयोः एकां गावीं एका एव गावी खलु? একটি গরু
তাদের দুজনের মধ্যে ভাগ করে নেবে। হুম। এই ভাগটা কি হবে? एकां गाभिं विभज्य स्वीकरिष्यति। একাং গাভিম विभज्य भाग করে বিভাজ্য বিভাজ্য स्वीकरिष्यतः বা स्वीकुरुतः। स्वीकुरुतः। तदापि एकः प्रश्नः अस्ति, एकां गाभिं नीत्वा केन प्रकारेण विभाज्यः कृतम्? केन प्रकारेण विभागः कृतः। केन प्रकारेण विभागः कृतः? तयोर्मध्ये ज्येष्ठः भ्रातः अवदत् कनिष्ठभ्रातां यत् कनिष्ठभ्रातरम् अवदत् यत् त्वं आवाम् एकां गाभिं अर्थं कुर्म। त्वं शेषार्धं स्वीकरोतु, अहं प्रथमार्धं ग्रहणं करोमि। अनन्तरं ज्येष्ठभ्राता त्रीणः आनीत्वा गाभिं खादयति। अतः परं कनिष्ठभ्राता तस्यां गाभिं दुग्धदोहनं कनिष्ठः भ्राता दुग्धदोहनं करोति। अनन्तरं ज्येष्ठभ्रातः জ্যেষ্ঠ ভ্রাতা কনিষ্ঠ ভ্রাতার স্নেহবশত এই কাজটি করেছিলেন। এখানেই শেষ। জ্যেষ্ঠ ভ্রাতা कनिष्ठ भ्रातरे स्नेहवशात् कार्यं ईदृशं कार्यं स्नेहवशात् ज्येष्ठभ्राता स्नेहवशात् ईदृशं कार्यं अकरोत् अथवा कृतवान्। अकरोत्। शुभं जी वदति वा? आम् महोदय। एकदा एकग्रामे एकः गोपः वसति। स गोपः एकदा एक कामधेनु गावः क्रीणोति। कामधेनुं क्रीणाति। प्रतिदिनं प्रातः स कामधेनु प्रतिदिनं प्रातः प्रतिदिनं प्रातः स कामधेनु কি বলে কামধেনুকে চড়াতে নিয়ে যেত। कामधेनुं चारयितुं नयति स्म।
गृह्णाति स्म। क्षेत्रं प्रति नयति स्म खलु। हा। अनन्तरम् एकदिनं स दृष्टवान् कामधेनु। दिने एकस्मिन् दिने हम्म, एकस्मिन् दिने सः दृष्टवान् वदतु एकदिनं स दृष्टवान् कामधेनु काम হুম, কাম- না ম্যাডাম হচ্ছে না, মাথায় আসছে না একদম। वदतु बङ्गभाषया वदतु। एकस्मिन् दिने सः दृष्टवान् किं दृष्टवान् একদিন তিনি দেখলেন একদিন তিনি দেখলেন যে তার সেই কামধেনু গরু একটি পাথরের উপর তার দুগ্ধ স্খলন করছে। सः एकस्मिन् दिने सः दृष्टवान् कामधेनुः एकस्मिन् किं वदतु एकस्मिन् दिने सः दृष्टवान् एकस्मिन् दिने सः दृष्टवान् कामधेनुः किं करोति दुग्धं। प्रस्तरखण्डस्य उपरि हा, हम्म, प्रस्तरखण्डस्य उपरि दुग्धं स्खलति। हम्म, তারপর সে সেখানে গিয়ে দেখলো সেই পাথরটি আসলে একটি শিবলিঙ্গ। सः तत् कुत्र गत्वा दृष्टवान् तत्र गत्वा दृष्टवान् वदतु सः सः तत्र गत्वा दृष्टवान् किं दृष्टवान् উম, সেই প্রস্তরখণ্ড আসলে একটি শিবলিঙ্গ। तर्हि तद् वदतु सः सः प्रस्तरखण्डः एकः शिवलिङ्गः भवति। एकं शिवलिङ्गम् अस्ति एकः शिवलिङ्गम् अस्ति। তৎপরই সহ তারপর সে সেখানে একটি মন্দির তৈরি করলো। তদনন্তরম সহ একম মন্দিরম कुत्र सः कुत्र तत्र तत्र एकं मन्दिरम् एकं मन्दिरं निर्मितवान् निर्मितवान्। अस्तु समीचीनं। पश्यन्तु अद्य सर्वेपि प्रयत्नं कृतवन्तः। एवं भवन्तः किञ्चित् किन्तु भवन्तः कथाम् उक्तवन्तः तत्र यथा पुस्तके भाषाः भवन्ति तथा न तथा चिन्तनीयं। लघु लघु वाक्यं स्वयं चिन्तयतु। पुस्तके यथा वाक्यानि भवन्ति तादृशानि चिन्तयन्ति चेत् मुखे संस्कृतं न भविष्यति। यथा वयं सम्भाषणं कुर्मः तथा सरलतया वाक्यानि चिन्तयन्तु। संस्कृतेन एव चिन्तनं कुर्वन्तु। यदा वङ्गभाषया चिन्तयति अनन्तरं तस्य ट्रान्स्लेशन् अनुवादं कुर्वन्ति तत्र काठिन्यम् अनुभविष्यति। সবথেকে ভালো খুব সহজ সরল ভাষায় সংস্কৃতেই চিন্তা করুন। अस्तु अस्तु तर्हि परीक्षा कदा अस्ति स्मरन्ति वा? आं महोदय कदा भवतां परीक्षा कदा? न जानामि महोदय। परीक्षायाः दिनाङ्कः न दत्तः आसीत् वा पूर्वं गतमासे? 9th मे। आम् तथैव आसीत् खलु। अस्तु अहं पुनः एकवारं ज्ञात्वा सूचनां दास्यामि कदा अस्ति परीक्षा कथं भविष्यति तत् सर्वं वाट्साप् गणे भवन्तः प्राप्स्यन्ते। अस्तु शान्तिमन्त्रेण समापयामः। कोऽपि शान्तिमन्त्रं वदति वा?
अहं वदामि वा? अवश्यं शुभं महोदय वदतु। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामया, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। हरि ओम तत्सत्। श्रीरामकृष्णाय अर्पणमस्तु। अस्तु, शुभरात्रि सर्वेषां कृते। धन्यवाद।